मन्दम्। अर्थः ज्ञायते? उत्तिष्ठतु, आगच्छतु। एकं वाक्यं लिखतु। अहल्या लिखति। शीघ्रं लिखतु, शीघ्रं लिखतु। अहल्या शीघ्रं लिखति। अहल्या कथं लिखति? अहल्या शीघ्रं लिखति। धन्यवादः। वयम् इदानीम् एकां क्रीडां क्रीडामः। अहम् इदानीम् एतस्य गणस्य एकं सुधाखण्डं ददामि, एतस्य गणस्य एकं सुधाखण्डं ददामि। भवती सुधाखण्डं तस्यै ददातु, सा तस्यै ददातु, एवं दातव्यम्। भवान् तस्मै ददातु, सः तस्मै ददातु। शीघ्रं दातव्यम्। यः गणः शीघ्रं कार्यं समापयति तस्य जयः। किन्तु दानसमये शीघ्रम् इति वक्तव्यम्। सुधाखण्डः भग्नः न भवेत्। ज्ञातम्? ज्ञातम्। आरम्भं कुर्मः। स्वीकरोतु। शीघ्रं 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 शीघ्रं। जल्दी, धीरे, इस अर्थ में हम शीघ्रम, मंदम अव्ययों का प्रयोग करते हैं। कुक्कुरः कथं पश्यति? सिंहः कथं गर्जति? कथं गर्जति, कथं भषति, एवं प्रश्नं कुर्मः। कैसा? इस शब्द के लिए हम कथम शब्द का प्रयोग करके प्रश्न पूछ सकते हैं। मम केशालङ्कारः अस्ति। केशालङ्कारः। इदानीं मम केशालङ्कारः कथम् अस्ति? सम्यक् नास्ति। सम्यक् नास्ति। कथमस्ति? सम्यक् नास्ति। अहं लिखामि। अहं लिखामि। न, सम्यक् लिखामि, सम्यक् लिखामि। सम्यक् अस्ति? सम्यक् अस्ति? अहं सम्यक् लिखामि। माधुरी सम्यक् गायति। ठीक या अच्छा, इस अर्थ में सम्यक शब्द का प्रयोग किया जाता है। अहं प्रातःकाले 6:00 उत्तिष्ठामि। अहं 6:00 उत्तिष्ठामि। भवती कदा उत्तिष्ठति? अहं प्रातःकाले 5:00 उत्तिष्ठामि। उत्तमम्। भवान् कदा उत्तिष्ठति? अहं प्रातःकाले 6:00 उत्तिष्ठामि। बहु समीचीनम्, उत्तमम्। अहं 10:00 भोजनं करोमि। 10:00 भोजनं करोमि। भोजने अहम् अन्नं खादामि। भवान् किं खादति? अहं भोजनानन्तरम् आम्रफलं खादामि। समीचीनम्। भवान् भोजने किं खादति? अहं भोजने रोटिकां खादामि। उत्तमम्। भवान् किं खादति? अहं भोजने लड्डु खादामि। उत्तमम्। लड्डुकं खादामि। भवान् किं खादति? अहं भोजनं रोटिकां खादामि। भोजने रोटिकां खादामि। भवान् किं खादति? अहं भोजने अन्नं खादामि। भवती किं खादति? अहं भोजने फलं खादामि। भवती किं खादति? अहं भोजने पायसं खादामि। अहं भोजने नावश्यकं, वदतु। भवती किं खादति? अहं मोदकं खादामि। उत्तमम्। भवती किं खादति? अहं रोटिकां खादामि। अहं सारं खादामि। अहम् अन्नेन सह क्वथितं खादामि। बहु समीचीनम्। अहम् अन्नेन सह क्वथितं खादामि। सारं खादामि। व्यञ्जनं खादामि। व्यञ्जनं पोलिकां खादामि।
सारः क्वथितं व्यञ्जनं लवणं भोजनस्य अन्ते तक्रं पिबामि। अहं भोजनस्य अन्ते तक्रं पिबामि। अर्थः ज्ञायते? बहु समीचीनम्। वयम् इदानीम् एकं सुभाषितं शृणुमः। छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्थाय वृक्षाः सत्पुरुषा इव छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्थाय वृक्षाः सत्पुरुषा इव वृक्षाः सत्पुरुषा इव। वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति। अस्मिन् सुभाषिते सुभाषितकारः वदति वृक्षाः सत्पुरुषाः इव। वृक्षाः सत्पुरुषाः यथा परोपकारं कुर्वन्ति तथैव कुर्वन्ति। कथम् इत्युक्ते वृक्षाः स्वयम् आतपे तिष्ठन्ति, स्वयं कष्टम् अनुभवन्ति, किन्तु अन्येषां जनानां छायां कल्पयन्ति, छायाम् अन्यस्य कुर्वन्ति, तिष्ठन्ति स्वयम् आतपे। तस्मिन् वृक्षे यानि फलानि भवन्ति तानि फलानि अपि वृक्षाः स्वयं न खादन्ति, फलान्यपि परार्थाय। एवमेव सत्पुरुषाः यत् सम्पादयन्ति तदपि अन्येषां निमित्तं, समाजनिमित्तमेव ते तस्य उपयोगं कुर्वन्ति। अतः वृक्षाः सत्पुरुषाः इव। इसका तात्पर्य है, जैसे वृक्ष स्वयं धूप में खड़ा रह के दूसरों को छाया देता है तथा अपने फल दूसरों के लिए देता है, वैसे ही सत्पुरुष स्वयं कष्ट सहन करके दूसरों की सहायता करते हैं। अहम् इदानीम् एकां लघुकथां वदामि। सरला कथा अस्ति, सावधानेन शृण्वन्तु। कश्चन ग्रामः आसीत्। तस्मिन् ग्रामे एकः पण्डितः आसीत्। सः महान् विद्वान्, अनेकेषु शास्त्रेषु निष्णातः आसीत्। सः प्रतिदिनम् अध्ययनं करोति, अध्यापनम् अपि करोति, प्रतिदिनं पाठनं करोति। दूरतः अपि छात्राः प्रतिदिनं तस्य समीपम् आगत्य शिक्षणं प्राप्नुवन्ति, प्रतिदिनं पाठार्थम् आगच्छन्ति। तस्य पण्डितस्य एकः एव पुत्रः आसीत्। पुत्रस्य विषये पण्डितस्य महती प्रीतिः आसीत्। सः पुत्रः अपि सम्यक् पठति स्म। एकस्मिन् दिने छात्राः यथा पूर्वं गुरोः समीपम् आगतवन्तः। गुरुः तान् सर्वान् यथा पूर्वं पाठितवान्। व्याकरणं वा न्यायशास्त्रं वा किञ्चित् शास्त्रं सः सर्वान् छात्रान् यथा पूर्वं पाठितवान्। छात्राः सर्वे पाठं श्रुत्वा
सन्तुष्टाः स्वग्रामम् अनन्तरं गतवन्तः। सायङ्कालः अभवत्। तस्मिन् दिने अकस्मात् तस्य पण्डितस्य पुत्रस्य महान् ज्वरः आगतः। सः औषधम् आनीतवान्, परन्तु प्रयोजनं नाभवत्। रात्रिसमये सः बालकः मृतः एव अभवत्। पण्डितस्य एकः एव पुत्रः, सः पुत्रः अपि मृतः अभवत्। पण्डितस्य महत् दुःखं जातं। सहजं सः बहु दुःखेन एव पुत्रस्य कार्याणि यानि करणीयानि तानि सर्वाणि कृतवान्। तस्य शिष्याः सर्वे अन्यग्रामेषु निवसन्ति। ते एतां वार्तां न जानन्ति। अनन्तरदिने प्रातःकाले ते सर्वे यथापूर्वं पाठार्थम् आगतवन्तः। गुरुः दृष्टवान्। सर्वे छात्राः पाठार्थम् आगतवन्तः। अनुक्षणं गुरुः स्वस्थाने उपविष्टवान्, सर्वानपि पाठितवान्। प्रतिदिनं यथा पाठयति तथैव 1 घण्टापर्यन्तं पाठनं कृतवान्। पाठः समाप्तः। छात्राः सर्वे गुरोः पुत्रं न दृष्टवन्तः। अद्य पुत्रः न दृश्यते, कुत्र इति तेषां संशयः अभवत्। ते गुरुं पृष्टवन्तः, भवतः पुत्रः कुत्र इति। तदा गुरुः पूर्वदिने प्रवृत्तं सर्वम् उक्तवान्। छात्राः उक्तवन्तः, कीदृशः भवान्, किमर्थम् अस्मान् पूर्वमेव न उक्तवान्? तदा गुरुः उक्तवान्, भवन्तः सर्वे दूरदूरग्रामतः पाठं श्रोतुम् आगतवन्तः। एतावन्तः शिष्याः दूरतः पाठं श्रोतुम् आगतवन्तः। अहं पाठं न करोमि चेत् भवतां सर्वेषां समयः व्यर्थः न भवति। अतः पाठनं मम धर्मः इति। वस्तुतः अस्माकं देशे एतादृशाः महात्मानः आसन्, ये अत्यन्त कष्टपरिस्थितौ अपि स्वकीयं जीवनं तथैव यापितवन्तः। कथायाः अर्थः ज्ञातः? धन्यवादः। नमो नमः।